छन्दे सप्तशते चतुर्थोऽध्यायः। ओम ऋषिरुवाच शक्रादयस्सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारि बले च देव्या तान् तुष्ट्वः प्रणतिरं ऋषिरोधरां सा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः देव्या यजाततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्तानुतास्म विदधातु शुभानि सा नः यस्या प्रभावमतुलं भगवाननन्तो ब्रह्मा हरश्च नैवक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मेः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सताङ्कुलजनप्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वम् किं वर्णजामतवरूपमचिन्त्यमेतत्किञ्चातिवीर्यमसुरक्षजकारि भूरि किञ्चाहवेषु चरितानि तवाति यानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतान् त्रिगुणापि दोषैर्निज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्या समस्तसुरतासु मुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवि स्वाहा शिवे पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनयेस्वधा च या मुक्तिहेतुरविचिन्त्य महावृता त्वमभ्यस्तसे सुनेतेन्द्रियतत्त्वसारैः मोक्षार्तिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासिसा भगवते परमा हि देवी शब्दात्मिकाः सुविमलर्गजुषान्निधानमुद्गेथरम्यपदपाठवताञ्च साम्नाम् देवित्रिजे भगवते भवभावनाय वार्तासि सर्वजगतां परमार्त्रिहन्त्रे मेधासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनोरसङ्गा श्रेः कैटबारि हृदयैककृताधिवासा गौरि त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्रबिम्बानुकारकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवकुपितं भ्रुकुटेकरालमुद्यच्छशाङ्कसदृशच्छवियन्न सद्यः प्राणान्मुमोच महिषस्तदजेव चित्रं कैजेर्वितेः कुपितान्तगदर्शनेन देवि प्रसीद परमा भवते भवाय सद्यो विनाशयसि कोपवते कुलानि विज्ञातमेतदधुने वेदस्तमे तन्नेतं बलं सुविपलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां तेषां यशांसि न च सेदति बन्धुवर्गः धन्यास्त एव निभृतात्मजभृत्यधारा येषां सदाभ्युदयदा भवते प्रसन्ना धर्म्यानि देव सकलान् सदैव कर्माण्यत्यादृतप्रतिदिनं सकृते करोति स्वर्गं प्रजाति च ततो भवते प्रसादाल्लोकत्र एपि फलदाननुदेवितेन दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्थैः स्मृता मतिमतीव शुभान् ददासि दारिद्र्यदुःखभयहारिनिकात्पदन्याः सर्वोपकारकरणाय सदार्द्रचित्ता येभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नामदरकाय चिराय पापम् सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवे दृष्ट्वैव किन्न भवते प्रकरोति भस्म सर्वासुरा निरिष्यत्प्रेणोषि शस्त्रम् लोकान् प्रयान्तु रिपवो भीषस्त्रपोता यत्थं मतिर्भवति तेष्वहितेषु साध्वे
खड्ग प्रभानिकर विस्फुरणैस्तथोग्रैः शूराग्रकान्तिनिवहेन दृशो सुराणाम् यन्नागता विलेमं सुमतिन्दुखण्डयो ज्ञानन्तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतद विचिन्त्यमतुल्यमन्यैः वीर्यञ्च हन्तृहृतदेव पराक्रमाणां वैरिष्वभिप्रकटितेव दजात्वयेत्थम् केनोपमा भवतु तैश्च पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपाः समरणश्चुरता च दृष्ट्वा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेनत्रातं त्वया समरमूर्ध्नि तेऽपि हत्वा नेतादिवं रिपुगणाभयमप्यपास्तमस्माकमन्मदसुरारिभवन्नमस्ते शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्जानिस्वनेन च प्राच्यां रक्ष प्रतीच्याञ्च चण्डिके रक्ष दक्षिणे भ्रामणेनात्मशूलस्य उत्तरस्यान्तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि ते रक्षास्मांस्तथा भुवम् खड्गशूलगदाद्येनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गेन तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्रे तथा गन्धानुलेपनैः भक्ता समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तुधूपिता प्राह प्रसाद सुमुखे समस्तान् प्रणतान् सुरान् देव्युवाच व्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितम् देवा ऊचुः भगवत्या कृतं सर्वन्न किञ्चिदवशिष्यते यदयन्यहतशत्रुरस्माकं महिषासुरः यदि चापि परोदेयस्तयास्माकं महेश्वरी संस्मृता संस्मृतात्वन्नो हिंसेथाः परमापदः यश्च मर्तस्तवेरेभिस्त्वां स्तोषत्यमलानने तस्य वित्तर्दिविभवैर्धनदारादिसम्पदां वृद्धजेऽस्मत्प्रसन्नात्वं भवेथाः सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाले बभूवान्तर्हिता नृप इत्थेतत्कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणे पुनश्च गौरी देहात्सा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणे तच्छृणुष्वमजाख्यातं यथावत्कथयामि ते ह्रीं ॐ जय जय मार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये चतुर्थः जगदम्बार्पणमस्तु।